सर्वत्र गोविन्द नाम संकीर्तनम् गोविन्द गोविन्द नारायणाखिल गुरो भगवन् नमस्ते 83வது दशकम् पौण्ड्रकवध वर्णनम् मुदल् श्लोकम् रामेथ गोकुलगते प्रमदा प्रसक्ते भूतानुपेत यमुनादमने मदान्धे स्वैरं समारमति सेवक वादमूढो दूतं न्ययुङ्क्त तव पौण्ड्रक वासुदेवः இரண்டாவது श्लोकम् नारायणोऽहमवतीर्ण इहास्मि भूमौ दत्से किल त्वमपि मामकलक्षणानि उत्सृज्य तानि शरणं व्रजमामिति त्वां दूतो जगाद सकलैर्हसितः सभायाम् மூன்றாவது श्लोकम् दूते धयातवति यादव सैनिकस्त्वं यातो ददर्शिथवपु किल पौण्ड्रकीयम् तापेन वक्षसि कृताङ्कमनल्पमूल्य श्रीकौस्तुभम् मकरकुण्डलपीतचेलम् நான்காவது श्लोकम् कालायसं निज सुदर्शनमस्य तोस्य कालानलोत्करकिरेण सुदर्शनेन शीर्षं च कर्तितममर्दित चास्य सैनम् तन्मित्रकाशिपशिरोऽपि चकर्थकाश्याम् ஐந்தாவது श्लोकम् जाड्येन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूट मतिश्चिरं सह सायुज्यमेव भवदैक्यधिया गतो भूत् को नाम कस्य सुकृतं कथमित्यवेयात् आरावद् श्लोकम् काशीश्वरस्य तनयोऽथ सुदक्षिणाख्यः शर्वं प्रपूज्य भवते विहिताभिचारः कृत्यानलं कमपि बाणरणातिभीतैः भूतैः कथञ्चन वृथैः सममभ्यमुञ्चत् ఏడవది श्लोकम् ताल प्रमाणचरणामखिलं दहन्तीं कृत्यां विलोक्य चकितै कथितोऽपि पौरैः द्यूत्योत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्तमाशु विससर्जितकालचक्रम् एटावद् श्लोकम् अभ्यापतत्यमितधाम्नि भवन्महास्रे हाहेति विद्रुतवति खलु घोरकृत्या रोषात् सुदक्षिणमदक्षिण चेष्टितं तं पुप्लोषचक्रमपि काशीपुरीमधाक्षीत् ஒன்பதாவது श्लोकम् स खलु विविधो रक्षो गाते कृतोपकृति पुरा तव तु कलया मृत्युम् प्राप्तुम् तदा कलतां गतः नरक सचिवो देशक्लेशम् सृजन् नगरान्तिके जटिति हलिनायुध्यन् अद्धापपात तलाहतः कडेसी श्लोकम् 10வது श्लोकम् साम्बं कौरव्यपुत्री हरणनियमितं सान्त्वनार्थी कुरूणां यातस्तद्वाक्यरोषोद् धृतकरिनगरो मोचयामास रामः ते घात्याः पाण्डवैरिति यदुपृतनाम्
नामुत्सवं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्त्यै निषेवे। ॐ सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्द गोविन्द। नारायणाखिल गुरो भगवन्नमस्ते।